ఓం శ్రీ గురుభ్యో నమః. హరి ఓం. ఓం గురుబ్రహ్మ గురుర్విష్ణు గురుర్దేవో మహేశ్వరః గురుః సాక్షాత్ పరబ్రహ్మ తస్మై శ్రీ గురవే నమః. గణానాం త్వా గణపతిజ్ఞం హవామహే ప్రియాణాం త్వా ప్రియపతిజ్ఞం హవామహే నిధీనాం త్వా నిధిపతిజ్ఞం హవామహే. వసో మమ ప్రణో యచ్చత్వర్యమా ప్రపూషా ప్రసరస్వతి ప్రవాగ్దేవీ దాదాతు నః. अर्यमणं बृहस्पतिमिन्द्रं दानाय चोदय वाचं विष्णुज्ञो सरस्वतीज्ञो सवितारं च वाजिनं पावकानः सरस्वती वाजेभिर्वाजिनीवती यज्ञं वष्टुधिया वासुः. ॐ श्रीगुरुभ्यो नमः. हरिः ॐ. ॐ स्वाद्वीं त्वा स्वादुना तीव्रां तीव्रेणामृतामृतेन मधुमतीं मधुमता सृजामि सग्गो सोमेन. सोमोऽस्यश्विभ्यां पच्य स्वसरस्वत्यै पच्यस्वेन्द्राय सुत्राम्ने पच्यस्व परितोषञ्चता सुतग्गो सोमो य उत्तमग्गो हविः. दधन्वायो नर्यो अप्स्वन्तरमृतामप्सुभे शजमपामुत प्रजस्तिभिः. अश्वाभवात वाजिनः तधन्वायो नर्यो अप्सन्तरा सुषाभसो ममद्रिभिः. वायोः पोतः पवित्रेण प्रत्यं सोमो अतिश्रुतः इन्द्रस्य युज्यः सखा. वायोः पोतः पवित्रेण प्रत्यं सोमो अतिद्रुतः इन्द्रस्य युज्यः सखा. पुनातीते परिश्रुतज्ञो सोमज्ञो सूर्यस्य दुहिता. वारेण जस्वादातना ब्रह्मक्षत्रं पावते तेजा इन्द्रियज्ञो सुराय सोमस्वत आसूतो मदाय. शुक्रेण देवदेवतापिबुरुग्धिरसेनान्नं यजामानाय धेहि. कुविदङ्गयवामन्तो एवं चित्यथा दान्त्यानुपूर्वं वियूय. इहे है ईशां कृणु हि भोजानानि ये बर्हिषो नमा उक्तिर्न जग्मुः. उपयामगृहीतोऽस्य शिभ्यां त्वा सरस्वत्यै त्वेन्द्राय त्वा सुत्राम्ने. एष तेजो निस्तेजासे त्वा वीर्याय त्वा बलाय त्वा. नानाहि वान् देवहि तज्ञो सदस्कृतं मासज्ञो दुच्छाथां परमेव्योमन्. सुरात्मसि सुष्मिनि सोमा एष मामाहिज्ञोऽसि स्वां योनिमा विशन्ति. उपयामगृहीतोऽस्याश्विनं तेजः सारस्वतं वीर्यामैन्द्रं बलम्. एष तेजो निर्मोदाय त्वा नन्दाय त्वा महासे त्वा. तेजोऽसि तेजोमयि धेहि वीर्यामसि वीर्यं मयि धेहि. बलामसि बलं मयि धेष्योजोऽस्योजो मयि धेहि. मन्युरासि मन्युं मयि धेहि सहोऽसि सहो मयि धेहि. या व्याघ्रं विशोचिको भौवृकं च रक्षाति. स्येनं पातत्रिनग्नो शज्ञो हग्नो सेमं पात्वग्नो हासः. यदा पिपेशा मातरं पुत्रप्रमोदितोऽधयन्. एतत्तदग्ने अर्णो भावाम्यहातो पितरो मया. सम्पृजस्थसम्मा भद्रेण पृङ्क्ता विपृजस्थविमा पापेन पृङ्क्ता. सुरावन्तं बर्हिषदग्नो सुवीरं यज्ञज्ञो हिन्वन्दमहिषा नमोभिः. दधाना सोमं दिवि देवता सुमदेमेन्द्रं यजामाना स्वर्गाः. यस्ते रथः सम्भ्रोत ओषाधीषु सोमस्य सुष्मसुराय सुतस्य. तेनाजिन्व यजामानं मदेन सरस्वतीमश्विना इन्द्रामग्निं. यमश्विना नमोचेरासुरादधि सरस्वत्यसूरोनिन्द्रियाय. इमन्तज्ञो शुक्रं मधुमन्तमिन्दज्ञो सोमज्ञो राजा आनमेह भक्षयामि. एतत्रारिप्तज्ञो रथनः स्वदस्य यदिन्द्रो अपि भक्षचीभिः. अहं तदस्य मनसा शिवेन सोमज्ञो राजा आनमेह भक्षयामि. पितृभ्यः स्वधायिभ्यः स्वधा नमः. पितामहेभ्यः स्वधायिभ्यः स्वधा नमः. प्रपीतामहेभ्यः स्वधायिभ्यः स्वधा नमः. अच्छन् पितरोमि मदन्त पितरोति तृपन्त पितराः. पितारस्वन्धद्वं पुनन्दो मा पितरः सोम्यासः पुनन्दो मा पितामहः पुनन्दो प्रपीतामहाः. पवित्रेण शतायुषा पुनन्दो मा पितामहः पुनन्दो प्रपीतामहाः.
पवित्रेण सतायुषा विश्वमायुर्व्यस्नवै अग्न आयोऽग्नोषि पवस आसुवोर्जमिषञ्चनः आरेबा आधस्वदुच्छुनाम् पुनन्तु मा देवजनाः पुनन्तु मनसा धियः पुनन्तु विश्वा भूतानि जाता वेदः पुनीहिमा पवित्रेण पुनीहिमा शुक्रेणादेवदीद्यात् अग्ने क्रत्वा क्रतोऽग्नोरनो यत्ते पवित्रामर्चिष्यग्ने वितातमन्तरा ब्रह्मतेना पुनातुमा पवामानस्सो अद्यनः पवित्रेण विचर्षणिः यः पोता स पूनातुमा उभाभ्यां देवसवितः पवित्रेण सवेना च मां पूनीः विश्वताः वैश्वदेवी पूनति देव्यागाद्यस्या मिमा बह्व्यस्तन्वो वेतपृष्ठाः तया मतन्तः सधमादेषु वयग्गुस्याम पतायोरयीनां ये सामानाः समानसः पितरो यमराज्ये तेषां लोकस्वधानमो यज्ञो देवेषु कल्पतां ये सामानाः समानसो जीवा जीवेषु मामकाः तेषाग्गुश्रीर्मयी कल्पतामस्मिन् लोके शतघ्नोषमाः द्वे श्रुति आसृन् पितॄणां महं देवानामुतमर्त्यानां ताभ्यामिदं विश्वमेधत्समेधि यदन्तरा पितरं मातरं च यदग्नो हविप्रजनानं मे अस्तु दशाभिरग्नो सर्वागणग्स्वस्तये आत्मसनि प्रजासनि पशुसनि संलोकसन्याभयसनि अग्निः प्रजां बाहुलां मे करोत्वन्नं पयोरेतो अस्मासु दत्ता हरिः ओम्।